ॐ विष्णवे नमः आषाढमासगुरुवार गुरुवारच्या निमित्ताने अवश्य श्रवणकरा श्रीविष्णुस्तुति ब्रह्म उवाच नमः शिराब्धिवासाय नागपर्यङ्कशायिने नमः दिव्यपादाय विष्णवे नमस्ते योगनेत्राय योगान्तर्भाविताय च तर्क्षासनाय देवाय गोविन्दाय नमो नमः स्पृष्टमात्राय चार्किने नमो रविन्दपादाय पद्मनाभाय विष्णवे भक्तर्चितसुपादाय नमो योगप्रियाय वै शुभङ्गाय सुनेत्राय माधवाय नमो नमः सुकेशाय सुनेत्राय सुललाटाय चक्रिणे सुवक्त्राय सुकर्णाय श्रीधराय नमो नमः सुवक्षसे सुनाभाय पद्मनाभाय वै नमः सुब्रुवे चारुदेहाय चारुदन्ताय शाकिने चारुजङ्घाय दिव्याय केशवाय नमो नमः सुनखाय सुशान्ताय सुविद्याय गदाभृते धर्मप्रियाय देवाय वामनाय नमो नमः अशुरग्नाय चोक्राय रक्षोग्नाय नमो नमः देवनामार्तिनाशाय भीमकर्मकृते नमः नमस्ते लोकनाथाय रावनांतकृते नमः